संस्कृतं नाम दैवी वाक् अनवाख्याता महर्षिभिः एतद्रीत्या इयं देवभाषा इति व्यपदेशं भजते। अनया भाषया देवाः व्यवहरन्तीति कृत्वा इयं देवभाषेति कथ्यते। अतएव अस्याः भाषायाः अनितरसाधारणवैशिष्ट्यमस्ति। यद्वैशिष्ट्यं जगति तले वर्तमानायाः अन्यस्याः कस्याः अपि भाषायाः नास्ति, तादृशं वैशिष्ट्यम् आवहन्ति इयं भाषा। अतएव इयं समादरणीया वर्तते। यथा वा जनन्याः विषये सर्वैरपि लोकैः श्रद्धावद्भिर्समादरवद्भिर्भवितव्यं, तथैव अस्याः अपि भाषायाः विषये अस्माभिः श्रद्धावद्भिर्नितरां भाव्यम्। अस्माकं संस्कृतिः सर्वा अपि अस्यामेव भाषायाम् उपनिबद्धा वर्तते। यदि भारतीया संस्कृतिः ज्ञातव्या चेत् तर्हि इयं भाषा अभ्यसनीया। इमां भाषाम् अनभ्यस्य अस्याः भाषायाः तत्त्वम् अनवाप्य अस्यां भाषायां परिचयम् अज्ञात्वा वयं संस्कृतेः तत्त्वं सनातनधर्मस्य तत्त्वं जानीमः इति कथयेयुः, तथापि यथावन्न भवितुम् अर्हति इति तु वस्तुस्थितिः। बहवो लोकाः वयम् अनुवादग्रन्थान् पठामः, अनुवादग्रन्थेभ्यः एव सनातनधर्मस्य तत्त्वं भारतीयसंस्कृतेः ज्ञानं प्राप्तुम् अवबोद्धुं प्रभवामः इति कथयेयुः, तथापि तस्य ज्ञानं यथावन्न भवितुम् अर्हति संस्कृतभाषां विना। अतएव बहवो विषयाः एवं भूताः अस्माकं शास्त्रेषु सन्ति, ये भाषान्तरैः अनुवदितुं नैव शक्यन्ते। कथं वा तान् विषयान् सम्यक् तेषां विषयाणां तत्त्वं संस्कृतभाषां विना ज्ञातुं प्रभवामः। एकः प्रसङ्गः महाकविकालिदासेन विरचिते अभिज्ञानशाकुन्तलनाटके आयाति। तत्र शकुन्तलायाः पुत्रस्य नाम सर्वदमन इति तत्र प्रसिद्धः। स एव भरतः अग्रे भरतः तस्यैव नाम्ना अस्य देशस्य नाम भारतं वर्षं सञ्जातं। सः महान् पराक्रमी चासीत्। यदा सः सर्वदमनः 5 वर्षीयः आसीत्, तदानीं 5 वर्षवयस्कः सः सर्वदमनः सिंहशावकान् गृह्णन् तस्य वदनानि च विस्तारयन् आसीत्। सः ब्रवीति, सर्वदमनमुखात् निस्सारितं वचनमिदं, जृम्भस्व जृम्भस्व दन्तांस्ते गणयिष्यामि इति सः गदति। जृम्भस्व इत्युक्ते मुखम् उद्घाटय, तव दन्तान् अहं गणयितुं वाञ्छामि इति सः ब्रवीति। तं वीक्ष्य आश्रमस्थाः आश्रमवासिनः, अहो अयं दुष्टोऽस्ति, नितरां दुष्टोऽस्ति, अत्रत्यानि सर्वाण्यपि सत्त्वानि पशुपक्षिणः अयं पीडयति इति विचारयन् तस्मै एकं मृण्मयं मयूरम् आनीय ददुः क्रीडार्थम् आश्रमवासिनः। काचन आश्रमस्था वदति यत् भो भरत, शकुन्तलावण्यं पश्य। शकुन्तः इति पक्षिणः नाम, तस्य लावण्यम् इत्युक्ते सौन्दर्यं पश्य। यदा सर्वदमनः शकुन्तला इति वर्णचतुष्टयश्रवणं करोति, तदा अहो मम माता कुत्र इति सः चिन्तयति। वर्णचतुष्टयश्रवणेन शकुन्तला इति वर्णचतुष्टयश्रवणेन तस्य मातुः स्मरणं तत्रागतं। किमिदम् अयं विषयः भाषान्तरे अनुवदितुं शक्यते वा? यदि भाषान्तरे अनुद्यते चेत् तर्हि तस्य मातुः स्मरणं कथमायाति? तदा नायात्येव। अतएव एवं भूताः बहवः विषयाः सन्ति, येषां तत्त्वेन सम्यक् प्रकारेण ज्ञानाय इयं भाषा अपेक्षिता विद्यते। सत्याञ्च ईदृशां स्थितौ पण्डितराजजगन्नाथो वा भवतु, अप्यदीक्षितो वा भवतु, आचार्यमम्मटो वा भवतु, सर्वैरपि विद्वद्भिः स्वकीयं तत्त्वम् अस्यामेव भाषायां सर्वैः उपनिबन्धुः। किमर्थं? तेषां तत्तन्मातृभाषायां प्रीतिर्नासीत् वा? किमर्थं तैः तमिळ्भाषायां स्वकीयं तत्त्वं नारचयन्, कर्णाटकभाषायां स्वकीयं तत्त्वं नारचयन्? तेषां मातृभाषायां प्रीतिर्नासीत् वा? आसीत्, किन्तु तेषाम् अयमाशयः, यद्यहं स्वकीयं तत्त्वं मातृभाषायां रचयेयं तदा अत्रत्याः एव प्रान्तीयाः जनाः
इमं ग्रन्थं पश्येयुः यद्यहं देववाण्यां स्वकीयं तत्त्वं विरचेयं तदा सर्वेऽपि जनाः अस्मै ग्रन्थाय स्पृहेयुः स्पृहेरीप्सितः। अतः इयं तु साहित्ये ये निपुणा तेषां वार्ता। अग्रे सरामः। भगवत्पादशङ्कराचार्यः तेन वेदान्तदर्शनमिति प्रतिपादितं तैः कस्यां भाषायां संस्कृतभाषायाम्। अतः संस्कृतभाषायाः वैशिष्ट्ये नास्ति किमपि अधिकम् इत्यलम्। अतः सत्याञ्च ईदृश्यां स्थितौ इदानीं केषाञ्चित् मतानुसारेण काचित् भ्रान्तिर्विद्यते दरीदृश्यते च। वस्तुतः संस्कृतम् इत्यस्मिन् विषये आङ्ग्लैः वैदेशिकैः अयं प्रचारः प्रचिचारः इयं भाषा मृतभाषा इति। न सर्वेषाम् अपि तु पण्डितानां कृते एव इयं भाषा विद्यते। तथा च एतत् श्रुत्वा न्यूनमतयः गतानुगतिकाः बहवो लोकाः इमां भाषाम् अनभ्यस्यन्तः आसन्। अतः अस्माकम् उपरि महान् दायित्वं विद्यते। इयं भ्रान्तिः अपनोदनीया दूरीकर्तव्येत्यर्थः। तथा च नेयं मृतभाषा अपि तु इयमेव अमृता भाषा इति तत्त्वं स्थापनीयं सर्वेषां हृदि। अतः सर्वेपि जागृताः स्युः सनातनधर्मस्य विषये स्वकीयसंस्कृतिविषये। अतः इयं भ्रान्तिः अपनोदनीया वर्तते। संस्कृतम् इति शब्देनैव संस्काराणाम् उत्पत्तिर्जायते। संस्कृतम् अयं शब्दः सम उपसर्गपूर्वक डुक्रियकरणे धातोः निष्ठा एतच्छास्त्रेण कता प्रत्यये सति पाणिनीयव्याकरणे संस्कृतमिति निष्पद्यते। यस्य अर्थः भवति सम्यक् प्रकारेण क्रियते यत्तत् संस्कृतम्। अतएव संस्कृता परिष्कृता परिशुद्धा सकलदोषरहिता इयं या सा भाषा संस्कृत इत्युच्यते। अस्माकं प्राचीनसमयेपि पशुपक्षिणः अपि अस्यामेव भाषायां वदन्तः आसन्। एकदा भवन्तः जानन्ति एव भगवता श्रीरामचन्द्रस्य आज्ञया हनुमान् भगवती मातरं सीताम् अन्वेष्टुम् अशोकवाटिकायां प्रति आगतः। तां दृष्ट्वा सः स्मरति चिन्तयति हनुमान् यदि वाचं प्रदास्यामि दुजातिरिव संस्कृतां रावणं मन्यमानामान् सीता भीता भविष्यति। यद्यम् उदात्तस्वरितपुरस्सरम् इमां भाषाम् अवलम्ब्य वक्ष्यामि चेत् इयं सीता रावणा इति चिन्तयिष्यति। भवन्तः पश्यन्तु प्राचीनसमयेपि संस्कृतस्य महान् आदरः आसीत्, परन्तु केनचित् कारणेन वयं दूरे गच्छामः संस्कृतपठनाय। सम्प्रतिकाले विदेशेषु अस्याः भाषायाः महान् आदरः दरीदृश्यते। केचन तत्र गुरुकुलानि बहूनि सन्ति। तथा च बहवः जनाः तु संस्कृतव्याकरणमेव पाठयन्ति तत्र विदेशेषु। कियत् इयत् लज्जास्पदं विद्यते। वयं संस्कृतभाषायाः दूरे गच्छामः, किन्तु तत्र पश्यामः चेत् सर्वेपि अत्र यतोहि इयम् अस्माकं भाषा विद्यते, अस्माकम् अधिकारः अस्याः भाषायाः उपरि विद्यते। अतः इयं भाषा अभ्यसनीया। वयं किमर्थं नैव पठामः? कश्चित् कथयति अस्यां भाषायां व्याकरणनियमाः बहवो सन्ति। अहं तान् पृच्छामि कस्यां भाषायां व्याकरणनियमाः न सन्ति? आङ्ग्लभाषायां न सन्ति, कन्नडभाषायां न सन्ति, ओडिशाभाषा सर्वासां भाषाणां व्याकरणनियमाः सन्ति। अतः अयं तु केवलं धूलिप्रक्षेपः विद्यते। सत्यञ्च इदमस्ति, अस्माकं श्रद्धा नास्ति। श्रद्धाया अभावात् वयं ततः न गच्छामः। अतः अस्याः भाषायाः कृते श्रद्धानिष्ठा च अपेक्षिता विद्यते। तथा च अस्माकं संस्कृते एव न केवलं भारतदेशस्य कल्याणं चिन्तयति, अपि तु सम्पूर्णविश्वस्य शान्तिम् अयं प्रयच्छति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत् इत्यस्ति अस्माकं भावना। वयम् इदं मम इदं तव इति भावना न भवति। अयं निजापरो वेति गणनालघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् इति अस्माकं संस्कृतिर्विद्यते। तथा च हिमालयात् समारभ्य यावत् इन्दुसरोवरं तन्मध्ये भारतीया देशाः, हिमालयात् आरभ्य इन्दुसरोवरपर्यन्तं यावन्तोऽपि जनाः सन्ति तावन्तः सर्वे भारतीयाः। भारतीय इति शब्दस्य अर्थो भवति तस्येदम् इति पाणिनिसूत्रद्वारा अयं शब्दः निष्पद्यते।
भारते भारतस्य इदं यत् तत् भारतीयम् उत वा भारतस्य इयमिति भारतीया भारतीया भारतस्य इयम् इत्युक्ते संस्कृति सैव भारतीया। अतः इत्युक्त्वा स्वकीयां वाचं विरमामि। जयतु संस्कृतं जयतु भारतम्।